अथ दशमः सर्गः। समस्कुरुतभृशं माधवगुणसारकोत्तरभिः भ्रुकुलतिलकस्थानं तापरः पापपान्थानाम्। दशमतिशिष्य कश्चित् शुभजन् कुतूहलन् काव्यमिवोचे सनायकस्त भुवनाध्वचेष्टितम् नवदेमापि सुरायुषा वयम् सकलं खलु किन्तु किञ्चिदपि शुश्रूषु जनाय वर्ण्यते क्वचिदीश्वरदेवे भूपम् खननम् पान्थजनम् विधावयन्तम् स्वमपि प्रतिचोदयन्मूचे क्रियया नो कुशलम् प्रबोध्ये प्रकारं प्रतीकर्तुं व्यविररामनो महीयो मतिमाहात्म्यात् वैवश्येन करङ्खलः नानेनानेनानेनो नूनेन अनुनुन्नानो नूनं नाने नूननानुन्न यमशेष भव प्रभव स्मरताम् असुखाभिरपैति न क्षेत्रमिदम् मरुतीदृशि भान्ति हि यस्तव यमशेष भव प्रभव स्मरता जनञ्चनीयक विभुर् विष्णुपद्यास्तं वैष्णवाग्रेसर आपदाप्तिर्निकैरेशैवृत विश्वप्लवं शालवाङ्कतः इमान् स्वस्वपूर्वाश्रयानात्मवाक्यात् सलीलं दयालु समूलाश्रयात्मा निधृन् अनादृत्य च अनन्यध्यां तदात्याययत्तां नदीं संस्मृतिं वारयत वारयत गिरिसदो मारयत मारयत पारमनात्मा आपतत आलपत इदुच्चै सत्वर राजपुरुषाचा न जडा जने पतत साहसा दहो
स्वयं ही वो बहुतया और वराम पतिम क्षेति पतिम दिदृक्षवः पतियाम के नकल चिकित्सथ वचसे त्यने न अरण्यरुण भूतगण नरेन्द्र इव मंत्र बलात् उदतारय हरिदयम् हरितश्च देवस हरितश्च समम् निर्विकार हरितोऽपि परीतः किंकर सहस्रक्येन सौरजन्नुदशीशः सिंहराडिवसृगा समूहे अप्रकम्प्य वपुरं दुरासुः सिंहस्तम् हरणेन नतम् प्राप्तमात्मनरान्तिकम् नृपः यक्ष्यसौ शिखरे स्थितो ब्रवीत् रिपुनृपप्रणिधि प्रतिशङ्कया पथिक पाटन कर्मणि दीक्षितै सुमुख मे पुरुषै परुषै यम भटैरिव नासि विंसितः अप्लव देव नदी तरणं ते अन्त कथं च चिकीर्षसि त्वम् तं नियतन्तमे प्रभृतिः स्माहमा पुरुषोत्तम योऽसौ विश्वदीप प्रदीप्तः पूर्म सर्वं परानुग्रहेण तमस्तावत् पूर्णमाशामुदिति इत्याद्यं तत् भाष्यया चित्रवाक्यम् गाम्भीर्यम् धृतुमुरुवीर्यमाय भावम् तेजोदम् गिरमपि देवायुक्ता राजास्य स्मुपलभ्य विस्मितोऽस्मै राजार्थम् स समर्पया दण्डार्ह बुद्धिविषयो नृपपुरुषाणाम् बुद्धिविषयो भवतमेष नीतिं प्रकाशयिपत्सु कार्यम् गन्तुं प्रभुः प्रसभतोऽपि तथा व्यधात् सः कदाचिच्चोराणां निकरमवनोक्याभिपततां अवस्थाप्य स्वीयान् करगपटपिण्डार्थमधिकृत्
अन्येते श्वेता नथमिथ इहा घात यदहो विभु सम्मोक्ष प्राग विजय इव तक अन्यत्र च चोरान धन्य प्रौ शूरान शत संख्यान आप्तान सजिघांसु एकेन तो एकेन तु शिष्येन कृष्ट कुठारान क्वचिच्छिलाच्छता भ्रमत् अमुं ससङ्घम् त्यजन् अपेक्ष्यदस्य वा पुनः कुतूहलात्तमानमन् सत्योच्छेदे स्वेच्छायातं व्याघ्राकारं दैत्यव्याघ्रम् प्रायारे प्रान्ते प्राज्ञः पाणेर्लीया देशे नास्य प्रापस नारायणत शुद्धशीलात्म प्रतिमा यासु स पद्मा सहितो दोषहित सन्निहितः पाराशर्य परतत्व प्रसिद्धि तात्पर्यार्थम परमं भारतस्य व्यक्तं वक्तुं नियुनक्ति स्म साक्षात् भुवने मन्यमानः तीर्थेषु तीर्थेषु च तीर्थः क्षेत्रे क्षेत्रविदां वरिष्ठः गोविन्द वाक्वञ्जसहाणुगोगाङ्गां पुनस्तुङ्गरङ्गमाला प्रवैरपेतामवलोक्य सिन्धुम् सरोज बंधुं च तदा सिन्धुं तटे निषण्णानधिकं विषण्णान् निरीक्ष्य शिष्यानतरत्सयेताम् न वानरेन्द्रस्य विलङ्घिताब्धे न वा नरेन्द्रस्य विहर्तुमस्या इमे स्मरंस्तद्वपुषोऽन्यथास्य शक्तस्य संकेत विपत् कथं तैः जगत्प्रदीपायित भोगनाढ्ये दिवाकरे मध्वदिवाकरे च अव्यक्तरूपे श्रियत्यजन्द्रा साम्बुडैस्तन्नयनाम्बुनि पदं पशोर्वा विनता तनूजः तीर्त्वा नदीं तावदीनसत्त्वः अनार्द्रवासकुतूहलार्द्रैः नृदेव भूदेव मुखैर्व भीतैररा ते
रतिमात्रमत्र न तारकैरप्यथ तारकैसः स्वतेजसा विस्मितभूपनुन्नैः प्रभेण शिष्या निरतारयत्ताम् विषङ्कटं स्वस्थटिनीं तटं ते दीपप्रदीप्तं जनताभिपूर्णम् सञ्चोदयत् पण्डितमण्डलाढ्यम् नाथावलोकोत्कहृदोऽभ्यपश्यन् आम्नाय माम्नाय विदां विदग्धम् स्वभावभेदं प्रवदन्तमत्र दैव्यां सभायामिव पद्मयोनिम् प्रैक्षन्त साक्षासुखतीर्थमेते प्राप्तस्ततो हस्तिनराजधानी मासानुवासे हसवासयोग्यान् मठान्तरेणन्तगुणान्तरः सन् एकान्तदेशे सरितो समीपे भिद्वा भुवं देवनदी जगाम शाखाविशेषेण निषेवितुं तं वाणी च यत्प्रेष्यतया कृतार्थान् शिवादिवन्ध्यानदत्र चित्रम् गुरुप्रबर्हस्य पदारविन्दम् विदूरतः सा प्रणनाममूर्ता औदार्यसौन्दर्यतनुं तनुं ताम् आलक्ष्य शिष्यै अतिविस्मितं तै तेनोपयातेन कदाचनाथ वाराणसीं पापनिवारणेन अवादिवानी बलिनस्वशिष्यान् विरोक्यलीलावसरेव लिप्तान् नियुद्धसिद्ध्यै युकपद्धिवीरम् मन्या भवन्तो भिवतन्तु मान्त्रात् समस्तशक्तिं नयुनक्ति यस्वाम् अत्रास्मदाज्ञां स निराकरोति इथीरयन् पञ्चदशैषयूनः प्राप्तान् प्रयुद्धान्युकपन्निपात्य उत्तीयतां यस्य समर्थता स्यात् इति ब्रुवानो शनकैर्जहास सौमेरवं गौरवमावहन्ति तवाङ्गमङ्गाङ्गुलयश्च नोऽङ्गे पुरा विनश्याम इतो दयालो स्वामिन् विमुञ्चेत्यदवंस्तदा ते तेनाथ मुक्तैरतिविस्मयस्तैः अवाप्यनालोच्य हि तत्स्वरूपम् यद्भ्रूविजृम्भेन स शम्भुशक्रम् जगत्समस्तं नियतं निकामम् सदा क्षमाक्षिप्तसमस्तपक्षको यथिः प्रभुं कोऽप्यमरावतीपदः जिगीर्षया ज्ञानसहायकर्मणः
तसाध्यतां साधनतेत्युदाहरत् संसाधितार्थे भगवत्ययुक्तिवित् पप्रच्छसज्ञानपदार्थमुग्रधीः ज्ञातः स ते ज्ञान्यसि चेन्न चेन्न स प्रश्नो घटेतेति निराकृतैशतम् विथततमतमोऽन्तं साधयन्त्यानितान्तम् सदसि सदसि रेजे व्याख्यया व्यासशिष्यः सकलसमयि हंस्तां भोज बन्धाभिनन्दी शरदि शरदि चन्द्रश्चन्द्रिका सम्पदेव जननं समये समये जगतः प्रथिते समये समये धमिते स निरासमये समये स्थितियुक् स्वभासमये समयेष्ठधिया वत्तस्वाध्यधि सर्वं दिव्येदं सोनिशं स्वतन्त्रो विष्णुः उज्झासय दुष्टानां संस्कुरु साधून् गुणाभिपूर्णोऽप्यगुणः असमोत्तमो मतोऽसौ श्रियः पतिर्विश्वतो विभिन्नात्मा परमान् प्रकाममर्थान् प्रकाशयामास सेत्याधीन् समानयानमास मायया ततयायमान् नयासनानासयान यातनाललनातया प्राज्ञो राज्ञां त्रिदिवपदवीं कौरवं क्षेत्रमाप्तः सस्माराथ स्वबृहृतिपदधस्ति युद्धोत्सवानाम् सत्यात्माध्यैरिह परिवृतो भाविमारी च दृग्भिः भीष्मेरैस्वैर्णिज नृपतनुहेति दृष्ट्यातितुष्टैः विप्रात्मेष क्षणार्थं कृतनतिरशिति श्रीऋषिकेशदेशे स्पष्टं दृष्टोऽप्यदृष्टः सपदि विहितवान् विस्मयं देहभाजाम् स्वप्ने स्वप्रेरितान्यस्थलगनिजन रूपाहृतैः भक्षभोज्यैः प्राज्यैः प्राभोजयत्स्वं गुरुम् अखिलगुरुम् वेदयन् वेदबन्धुम् अवाप्तवान् पुनरिषु पातमस्मरद्रमापतिं स परशुराममादरात् स राजकेयुरुकदलीसहस्रकं तदादत् अभ्यवहृति दत्तमुत्तमम् स्वशङ्करपदद्विजोपहृदमाप्य गोवाख्यगाम् गरिष्ठगदलीलसदशशती चतुष्कं चरन् पयः कलश पञ्चकत्रिक युगाभिपूर्णं पपहाम् वधुष्टगदिरप्यभून्नृप नृपमण्डलैरुध्यतै अयमेव गोविषयतोऽपि कुत्रचेत् सदसि जनथाथितो जवात्
पुष्पमुत फलमहो विदधे जनसुप्तिधानुपम गानसंपदा धन्यो मस्यतना किना महितहृद्भान समोजस्ययो मध्वोध्वस्त दुरागमोघ्य हिमगुषीः काममायामहृत् विष्णुं विश्वजयप्रदं सहि नमन् सेव्यं सुसौख्यं मुदा धाक्षाच्छीधरम् आमयादिविरहि यो हि सुहृत् सर्वदा इति भुवनविभूषणस्य भूयांसि अविगणितानि कृतान्तराणि हन्त श्रवणमननकीर्तनैरभीष्टं प्रतिदधतीत्यमराः प्रकीर्तयन्ति इति विविधगोधारावारैः विशारदवारिदो हरिपदरतो विद्याद्विद्युत् प्रदीपितदिङ्मुखः भवभयमहाघर्मोत्तप्तं सदङ्घ्रिपमण्डलं सफलसुमनः सान्द्रानन्दं व्यधादविपल्लवम् इति श्रीमत्कविकुलतिलक श्रीमत्त्रिविक्रमपण्डिताचार्यसुत नारायणपण्डिताचार्यविरचिते श्रीमत्सुमध्वविजये महाकाव्ये आनन्दाङ्के दशमः सर्गः।